ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। तत्र वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य प्रथमं प्रकरणं संज्ञाप्रकरणम् अस्माभिः गतपाठे उपसंहृतं। तत् प्रकरणं सम्पन्नतां गतं। तस्य प्रकरणस्य अन्तिमे पाठे अस्माभिः तत्र हलोनन्तराः संयोगः इति सूत्रस्थः कश्चन विशिष्टः विचारः कृतः। नाम तत्र समुदायस्य एव एषा संयोगसंज्ञा भवति, न तु प्रत्येकं तत्र संयोगसंज्ञां प्राप्नोति व्यञ्जनं। किञ्च त्रिषु व्यञ्जनेषु सत्सु अपि अथवा ततोपि अधिकेषु व्यञ्जनेषु सत्सु अपि अथवा अधिकानां व्यञ्जनानां बहूनां वा व्यञ्जनानां संयोगे सति अपि द्वयोः एव संयोगसंज्ञा भवति इति पठितं। तत्सम्बद्धानि विशिष्टानि प्रयोजनानि तु गच्छताकालेन अग्रिमेषु प्रकरणेषु यत्र यत्र संयोगं निमित्तीकृत्य कार्यम् अस्माभिः सम्मुखीकरिष्यते तत्र स्पष्टीभविष्यन्ति। ततः परं ह्रस्वं लघु, ह्रस्वं यद्भवति तद् लघुसंज्ञं भवति इति सूत्रं पठितं। तस्य उदाहरणमपि दृष्टं। पुगन्तलघुपदस्य च इत्यादि इत्यत्र। ततः परं संयोगे गुरु, संयोगे परे ह्रस्वं गुरुसंज्ञं भवति। तस्य गुरोश्च हलः इत्यादिषु शिक्षा इत्यादीनाम् उदाहरणानां साधनाय अस्माभिः प्रयोजनं दृष्टं। ततश्च दीर्घञ्च इति सूत्रम् अस्माभिः पठितं। दीर्घञ्च गुरुसंज्ञं भवति, नाम दीर्घं यद्भवति तस्यापि गुरु इति संज्ञा भवति इति। तस्य च गुरोरन्तोऽनन्त्यस्याप्यैकैकस्य प्राचाम् इत्यादिषु तत्र प्रयोजनानि अस्माभिः उदाहरणमुखेन सामान्येन चर्चितानि, विशेषेण तु अग्रे द्रक्ष्यन्ते इत्येवञ्च प्रथमं प्रकरणं संज्ञाप्रकरणं समाप्तिं गतम्। तदिदानीम् अस्माभिः अग्रिमं प्रकरणम् अस्मिन् पाठे, अद्यतनपाठे प्रविश्यते। अग्रिमं प्रकरणं भवति, तस्य आरम्भः एवं क्रियमाणः वर्तते ग्रन्थकारेण, अथ परिभाषाप्रकरणम् इति। अथ इति मङ्गलार्थम् उपयुज्यते किञ्चन अव्ययम् इति अस्माभिः अथसंज्ञाप्रकरणम् इत्यत्रापि पठितमासीत्। अतः अत्रापि तद्वदेव। किञ्च मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च भवन्ति शास्त्राणि यानि तानि प्रथन्ते वीरपुरुषाणि च आयुष्मत्पुरुषाणि भवन्ति इति भाष्यवचनम् अपि अस्माभिः आरम्भे पठितं। नाम मङ्गलं विधेयम्, आत्मबलसंवर्धनाय मङ्गलं विधेयम् अस्तु भवतु। नाम अग्रे किमुच्यते? परिभाषाप्रकरणम् इति। अथ परिभाषाप्रकरणम् इति परिभाषाप्रकरणस्य प्रथमः पाठः एषः आरब्धः भवति। पश्यन्तु मित्राणि, यथा व्याकरणशास्त्रे प्रवेशार्थं संज्ञाप्रकरणस्य अथवा आधारभूतानां संज्ञासूत्राणाम् अपेक्षा भवति, यानि च संज्ञासूत्राणि अस्माभिः संज्ञाप्रकरणे पठितानि, तद्वदेव परिभाषाणामपि तत्र व्याकरणशास्त्रे प्रवेशार्थम् अस्ति काचित् आवश्यकता। काचित् इति न उक्त्वा महती आवश्यकता अस्ति इत्येव अहं कथयामि। यथा पूर्वं मया उक्तमेव आसीत् संज्ञाप्रकरणस्य आरम्भे यत् तत्र संज्ञाप्रकरणं परिभाषाप्रकरणं च एतत् प्रकरणद्वये अस्माकं पूर्णतया अधिकारः अपेक्षितः एव। अत्र विद्यमानाः ये विषयाः सन्ति तेषां विषयाणां
पूर्णतया स्पष्टतायाः परमेव वयम् अग्रिमाणां विषयाणां सरलतया अवगमनं कर्तुं शक्ष्यामः। समीचीनम्। अतः तत्र परिभाषाप्रकरणम् इदानीम् अस्माभिः अग्रे पठिष्यते। तत्र आदौ का नाम परिभाषा इति अस्माकं स्पष्टता भवेत्। यथा का नाम संज्ञा इति अस्माभिः पूर्वं पठितम्, एवमेव का नाम परिभाषा इत्यपि अस्माभिः इदानीं पठिष्यते। अपि च षड्विधानि यानि सूत्राणि वर्तन्ते तेषु षड्विधेषु सूत्रेषु संज्ञा च परिभाषा च द्वितीयः प्रकारः अस्माभिः एकया कारिकया तत्र पठितः आसीत् सूत्रस्य। सः प्रकारः परिभाषासूत्रम् इत्येव भवति। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति पठितम् आसीत्। अतः अत्र परिभाषासूत्राणि अस्माभिः पठिष्यन्ते। परिभाषा नाम का आदौ तद् अस्ति ज्ञातव्यम्। परिभाषा इत्यस्य परिभाषा एवं भवति, अर्थात् परिभाषा इत्यस्य लक्षणं किम् इति चेत् अनियमे नियमकारिणी परिभाषा इति तत्र उच्यते। नाम यदा कश्चन अनियमः प्रसक्तः भवति, शब्दानाम् अन्वाख्यानसम्बद्धः नियमः यदा अन्वाख्यानसम्बद्धः यदा कश्चन अनियमः प्रसक्तः भवति, तन्नाम तत्र अन्वाख्यानपक्षः नाम यदा वयं शब्दानां व्युत्पत्तिं कुर्वन्तः भवामः, तेषां शब्दानां व्युत्पत्तिसमये यदि पाणिनीयसूत्राणि यानि वर्तन्ते तानि सूत्राणि तैः सूत्रैः एव अनपेक्षितस्थले प्रवृत्तिः जायमाना भवति, अथवा तेषां सूत्राणां कथं प्रवृत्तिः भवति, प्रवृत्तिः अत्र प्रवृत्तिः भविष्यति वा न वा, एतादृशः यदा अनियमः जातः भवति, अथवा सूत्रे विद्यमानानां विभक्तीनां कः अर्थः, किं लोके यथा अर्थः स्वीक्रियमाणः वर्तते तादृशः एव अर्थः अत्रापि स्वीक्रियते वा, अथवा अत्र कः नियमः। अतः एतादृशेषु बहुषु अनियमेषु प्रसक्तेषु अथवा क्वचित् कस्मिंश्चित् अनियमे प्रसक्ते आगत्य अस्माकं कृते नियमं बोधयति यद्वचनं तद्वचनं परिभाषा इत्युच्यते। अथवा अनियमे नियमकारिणी, नाम अनियमे प्रसक्ते सति आगत्य नियमं करोति या सा नियमकारिणी उच्यते परिभाषा, सा भवति परिभाषा। तत्तत् सर्वं भवन्तः अग्रे अस्मिन् प्रकरणे पठिष्यन्ति एव। नाम अत्र कीदृशः अनियमः प्रसक्तः, अनया च परिभाषया तत्र कथं कार्यं क्रियते इति। समीचीनम्। अन्यविधरीत्या अपि परिभाषा इत्यस्य लक्षणं वक्तुं शक्यते। परितः भाष्यन्ते नियमाः यया सा परिभाषा, एवमपि अस्याः परिभाषा इति शब्दस्य विग्रहः विद्वद्भिः तत्र क्रियते। समीचीनं। परितः भाष्यन्ते नियमाः यया सा परिभाषा इति भवति। नाम यस्मिन् स्थले अनियमः प्रसक्तः तत् स्थलं प्रति आगत्य अथवा सूत्रकारेण तत् स्थलं प्रति तत् परिभाषा नियमः अथवा परिभाषा वचनं निर्मितं भवति, तद्वचनं तत्रैव आगत्य परितः नियमबद्धं कृत्वा अथवा तत् स्थलं तत् शब्दविशेषम् अथवा तद् विधानविशेषं परितः नाम सर्वतः सर्वस्मादपि पक्षात् नियमे बद्धं कृत्वा
तत्र शब्दान्वाख्याने नाम शब्दानां व्युत्पादने कस्याश्चित् मर्यादायाः रक्षणं करोति। समीचीनम्। अपि च समग्रमपि शास्त्रं सुबद्धं भवति। अपि च शास्त्र अध्येता अपि तत्र सरलतया शास्त्रे प्रवेशं करोति, शास्त्रस्य च अर्थावगमनं तस्य भवति, शास्त्रस्य बोधः भवति, किञ्च अनुशासनं नाम शब्दानुशासनं यद् क्रियमाणम् अस्ति तस्य अनुशासनस्यापि कश्चन नियमः तत्र भवति परिभाषाभिः। अतः परितः भाष्यन्ते नियमाः यया अथवा याभिः सा परिभाषा अथवा ताः परिभाषाः। एवं परिभाषाशब्दस्य तत्र निर्वचनं क्रियते। परिभाषासूत्राणि यथा तत्र अष्टाध्याय्याः द्वितीयं सूत्रमेव परिभाषासूत्रं वर्तते, इको गुणवृद्धि। तदेव अस्मिन् प्रकरणे अपि प्रथमतया वयं पठिष्यामः। एवमेव अचश्च स्थानेन्तरतमः अलोन्त्यस्य एतादृशानि सूत्रोक्तानि परिभाषावचनानि भवन्ति। नाम परिभाषाणाम् अपि त्रयः प्रकाराः भवन्ति। सूत्रपरिभाषा, ज्ञापकसिद्धपरिभाषा, वाचिनीकी च परिभाषा। समीचीनं। तत्र सूत्रपरिभाषा तु तत्र साक्षात् सूत्रत्वेन एव पठ्यते। यथा इको गुणवृद्धिः, अचश्च स्थानेन्तरतमः, नाम सूत्रकारेण याः परिभाषाः पठिताः ताः परिभाषाः साक्षात् सूत्रपरिभाषाः इत्युच्यन्ते। तर्हि एका सूत्रपरिभाषा अन्याः इतोपि भवन्ति, नाम लोकन्यायसिद्धपरिभाषा, ज्ञापकसिद्धपरिभाषा, वाचनीकी च परिभाषा। लोकन्यायसिद्धाः काश्चन परिभाषाः भवन्ति। यथा उदाहरणाय तत्र गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति लोके दृश्यते। लोके बुद्धिमन्तः ये भवन्ति जनाः, ते जनाः यदा मुख्यं कार्यं कर्तव्यं भवति तदा गौणं कार्यं न कुर्वन्ति, मुख्यमेव कार्यं कुर्वन्ति। तत्र गौणमुख्ययोः मुख्यस्य कार्यस्य तत्र करणे एव सम्प्रत्ययः नाम प्रवृत्तिः भवति इति। अतः तादृश्याः अपि परिभाषाः तत्र व्याकरणशास्त्रे स्वीक्रियन्ते। लोकन्यायसिद्धवचनानि अपि अत्र परिभाषात्वेन स्वीक्रियन्ते। ताः परिभाषाः अग्रे अग्रे ज्ञास्यन्ते। एवमेव ज्ञापकसिद्धाः परिभाषाः भवन्ति। यथा नाम पाणिनेः सूत्राणि यानि भवन्ति, पाणिनिः क्वचित् कञ्चन वचनम् अथवा किञ्चन वचनं तत्र अतिरिक्तम् उक्त्वा कस्यचित् वचनस्य ज्ञापनं करोति, अथवा क्वचित् कञ्चन वचनं व्यर्थं कृत्वा कमपि सिद्धान्तविशेषं ज्ञापयितुम् इच्छति। अतः नाम तद्वचनं साक्षात् सूत्रकारेण नोक्तं भवति, परन्तु सूत्रकारस्य किमपि वचनं दृष्ट्वा तस्य वचनस्य वैयर्थ्येन वा अथवा अतिरिक्तवचनसामर्थ्याद् वा तत्र कश्चन सिद्धान्तः यः ज्ञापितः भवति, यः विवक्षितः भवति सूत्रकारस्य, तेन ज्ञापितेन सिद्धान्तेन अस्माकं पुरतः यः विषयः उपस्थितः भवति, तादृशः सः विषयः अथवा तादृशं तद्वचनं ज्ञापकसिद्धं भवति। ज्ञापकसिद्धा परिभाषा सा भवति इति। तत्र तेषां विषये अपि वयम् अग्रिमेषु प्रकरणेषु विस्तरेण पठिष्यामः। नाम ज्ञापकसिद्धपरिभाषाः काः कीदृश्यश्च भवन्ति इति। एवमेव वाचिनीक्यः अपि काश्चन परिभाषाः भवन्ति। वाचिनीकी परिभाषा का भवति, कीदृशी भवति, तद्विषये अपि वयम् अग्रे विस्तरेण पठिष्यामः। सद्यः आसां परिभाषाणां अनुक्षणम् उदाहरणानां दानाय अहं प्रवृत्तिं न करोमि।
कुतः इति चेत् अस्माभिः अस्मिन् प्रकरणे एव आसु काश्चन तु पठिष्यन्ते, काश्चन इतः अग्रे अपि पठिष्यन्ते। यथा संज्ञाप्रकरणे सर्वाः अपि परिभाषाः सर्वाः अपि संज्ञाः न सन्ति, नाम सर्वाणि अपि संज्ञासूत्राणि तत्र संज्ञाप्रकरणे न व्याख्यातानि, आधारभूतानि एव सन्धिप्रकरणे सूत्राणाम् अवगमनाय यावन्ति संज्ञासूत्राणि अपेक्षितानि सन्ति तावन्ति एव संज्ञासूत्राणि संज्ञाप्रकरणे तत्र व्याख्यातानि। एवञ्च परिभाषाप्रकरणे अपि तथैव अस्ति। अत्र ताः एव सूत्रपराः परिभाषाः, नाम सूत्रात्मिकाः परिभाषाः, अपि च ताः एव लोकन्यायसिद्धपरिभाषाः अथवा ज्ञापकसिद्धपरिभाषाः अथवा वाचनिकपरिभाषाः, ताः एव अत्र व्याख्यास्यन्ते, यासाम् अग्रे सन्धिप्रकरणे आधिक्येन अपेक्षा भविष्यति। अन्यास्तु तत्र तत्र अग्रिमे शास्त्रे अस्माभिः व्याख्यास्यन्ते, परन्तु अत्र तावत् सामान्येन अस्माकं ज्ञानम् इदम् अवश्यं भवेत् एव यत् तत्र परिभाषा इत्यस्य कः अर्थः, परिभाषा इति शब्दस्य लक्षणं किम्, अपि च परिभाषायाः कति प्रकाराः। सामान्येन अस्माभिः तत्र सूत्रपरिभाषाः, लोकन्यायसिद्धपरिभाषाः, ज्ञापकपरिभाषाः, ज्ञापकसिद्धपरिभाषाः अथवा वाचनिक्यः परिभाषाः इति त्रिचतुराः भेदाः दृष्टाः। अतः एतान् भेदान् वयं बुद्धौ स्थापयिष्यामः। ततश्च वयम् अधुना परिभाषाप्रकरणे प्रवेशं कुर्मः। तत्र परिभाषाणां विषये एकः विषयः इतोपि मुख्यतया वक्तव्यः वर्तते। परिभाषाणां विषये अध्येतृषु अध्ययनाय पक्षद्वयं भवति। संज्ञासूत्राणां विषये अपि परिभाषासूत्राणां विषये अपि। नाम केचन अध्येतारः यत्र ताः परिभाषाः पठ्यन्ते, अष्टाध्यायीक्रमे वा कौमुदीक्रमे वा, तत्र एव तासां परिभाषाणाम् उदाहरणानि अपि दृष्ट्वा तत्र कथम् इमानि उदाहरणानि सङ्गतानि भवन्ति, तत्र कथम् इमानि सूत्राणि, संज्ञासूत्राणि वा अथवा परिभाषासूत्राणि वा तत्र कार्यं कुर्वन्ति इति तेषाम् उदाहरणानाम् आदौ एव सङ्कलनं कृत्वा पूर्णतया तत्रैव स्पष्टतां कुर्वन्ति, तत्रैव विषयं ते अवगच्छन्ति। एवञ्च काचित् अध्ययनस्य परिपाटी केषुचित् छात्रेषु तथा भवति। ते सद्यः परिभाषा अस्ति, अस्याः परिभाषाः अयम् अर्थः भवति, तावदेव पठन्ति। यत्र सन्धिप्रकरणे वा समासप्रकरणे वा तद्धितप्रकरणे वा षड्लिङ्गप्रकरणे वा यत्र तस्याः परिभाषायाः आवश्यकता भवति, तत्र गत्वा आवश्यकतायां सत्यां पुनः पठितं तं नियमं संस्मृत्य अग्रे तत्र यस्मिन् प्रकरणे उदाहरणम् आगच्छति तत्रैव आं सा परिभाषा तत्र पठिता आसीत्, अतः अस्याः परिभाषायाः वयम् अत्र एवं रीत्या प्रवृत्तिं कुर्मः। एवं रीत्या पक्षद्वयमपि अध्ययनपरिपाट्याः वर्तते। एतत् पक्षद्वयमुच्यते यथोद्देशपक्षः अपि च कार्यकालपक्षः। यथोद्देशपक्षः नाम यत्र परिभाषा पठ्यमाना वर्तते तत्रैव तस्याः परिभाषायाः उदाहरणमपि आदाय तस्मिन् उदाहरणे पूर्णतया सङ्गतिं कृत्वा तत्रैव पूर्णं समग्रं विषयं वयं जानीमः अथवा अध्येतारः ज्ञातुं यतन्ते। तस्य लाभः तु अस्ति, अग्रे सौकर्यं भवति, सरलता जायते। समीचीनं। कार्यकालपक्षः कः नाम यत्र अधुना परिभाषा पठिता, सूत्रार्थः पठितः, पर्याप्तः, परन्तु यत्र येषां संज्ञासूत्राणाम् अथवा परिभाषासूत्राणाम् अपेक्षा भविष्यति तत्रैव वयं पठिष्यामः, चिन्ता नास्ति।
अधुना किमर्थम् अत्र वृथा एव कालः यापनीयः अथवा वृथा कुतः बुद्धौ भारः स्वीकर्तव्यः। यद्यपि बोधः तथापि भवति, परन्तु तथा पुनः गतप्रकरणम् आगत्य पुनः तस्याः परिभाषायाः स्मरणं कृत्वा पुनः तत्र सूत्रे तस्याः परिभाषायाः अथवा तस्याः संज्ञायाः प्रवृत्तिः दर्शनीया भवति। अतः यदि वयं यथोद्देशपक्षम् आदाय एव पठामः तर्हि अस्माकम् अग्रे कश्चन लाभः तु भवति। झटिति वयं शास्त्रे प्रवेशं करिष्यामः, सुदृढतया च प्रवेशं करिष्यामः। यद्यपि समग्रं संज्ञाप्रकरणम् अस्माभिः एतावता यथोद्देशपक्षमादाय एव पठितं वर्तते। मया तत्र तत्र येषां सूत्राणाम् उदाहरणानि पुस्तके नासन् तानि सूत्राणि तेषां सूत्राणाम् उदाहरणानि अपि भवतां कृते सरलतया उक्तानि। तत्र तत्र संज्ञासूत्राणां प्रवृत्तिः कृता। इतः परमपि वयं तथैव करिष्यामः। काचित् स्पष्टता भवति। अपि च व्याख्याता अपि, यं व्याख्यातारं वयं पठन्तः स्मः, सः व्याख्याता अपि तत्र तथैव कृतवान्। क्वचित् सः उदाहरणानि दत्तवान् अपि, क्वचित् उदाहरणानि नापि दत्तवान्, परन्तु प्रायशः उदाहरणानि सः दत्तवान्। अतः यथोद्देशपक्षमादाय एव सः अस्माकम् अध्ययनं कारितवान् अस्ति एतावता। एतादृशपक्षद्वयमपि शास्त्रस्य पठने वर्तते। यथोद्देशं संज्ञापरिभाषं, कार्यकालं संज्ञापरिभाषम् इति। तस्मिन् विषये नाम एतदपि द्वयं परिभाषाद्वयं भवति। एषापि काचित् परिभाषा अस्ति। का? यथोद्देशं संज्ञापरिभाषम्, एवं च यथोद्देशं कार्यकालं संज्ञापरिभाषम् इति। तद्विषये उद्ग्रन्थेषु विस्तरेण चर्चा क्रियते। तेषां चर्चा तु सद्यः अत्र न क्रियमाणा वर्तते, व्याख्यात्रापि न क्रियमाणा वर्तते। परन्तु भवतां स्पष्टतार्थं, भवतां संज्ञानार्थम् एषः कश्चन विषयः भवतां सविधे अत्र उक्तः, यस्य निश्चयेन क्वचित् तत्र प्रयोजनं भवति। अस्तु। एवञ्च का नाम परिभाषा? परिभाषायाः सामान्यतया कति प्रकाराः भवन्ति? संज्ञासूत्राणां परिभाषासूत्राणां च पठनस्य किं मुख्यं परिपाटीद्वयं वर्तते, तत्रापि मुख्या लाभप्रदा परिपाटी च का वर्तते इति एतावत्पर्यन्तम् अस्माभिः श्रुतं ज्ञातं भवतु। इदानीं वयं परिभाषाप्रकरणस्य प्रथमे सूत्रे प्रवेशं कुर्मः। समीचीनं। तत्र प्रथमं सूत्रं भवति। अष्टाध्याय्याम् अपि इदं प्रथमम् एव परिभाषासूत्रं भवति। प्रथमं सूत्रं तु नास्ति, प्रथमं परिभाषासूत्रं वर्तते। वृद्धिरादैच् अदेङ् गुणः इको गुणवृद्धि इति खलु उच्यते। अतः इको गुणवृद्धि इति तृतीयं यत् सूत्रं वर्तते तत् प्रथमं परिभाषासूत्रं वर्तते। अतः तत्र सूत्रम् इको गुणवृद्धि इति वर्तते। तत्र पदच्छेदः द्रष्टव्यः। इकः इति एकं पदं वर्तते, गुणवृद्धि इति च द्वितीयं पदं वर्तते। इकः इति इत्यत्र मूलशब्दः कः? इक् इति हलन्तः मूलशब्दः एषः। इक् इति ककारान्तः, क इति हल् अस्य अन्ते वर्तते। इक् कः अस्ति इति चेत् इक् इति प्रत्याहारः अस्ति। वयं जानीमः, संज्ञाप्रकरणे पठितः अस्ति प्रत्याहारः। तत्र के वर्णाः अन्तर्भवन्ति? इ उ ऋ लृ इति एते वर्णाः अन्तर्भवन्ति। इकः इति यत् पदं श्रूयते तत्र सन्धिवशात् ओ इति श्रूयते वस्तुतः सूत्रे। इको गुणवृद्धि कुतः? यतः मूलस्थितिः तत्र भवति इकस्, सस्थाने रु, ससजुषोरुः इकरु, तस्य उत्वम्, एवं खलु हसि च इत्यनेन। अतः इक उ गुणवृद्धि, ततः
इक उ अनयोः गुणः भवति इको। वस्तुतः अस्ति किं तत्र इकः इति अस्ति, सन्धिवशात् ओ इति श्रूयमाणः वर्तते। तच्च सन्धिकार्यं वयम् अग्रे पठिष्यामः। समीचीनम्। इकः इत्यत्र का विभक्तिः इति चेत् षष्ठीविभक्तिः अस्ति। षष्ठीविभक्तिः अस्ति वा न वा इत्यत्र अस्ति विचारः, अग्रे व्याख्यायां स्फुटः भविष्यति। सद्यः मया सामान्येन उक्तं षष्ठीविभक्तिः अस्ति, यद्यपि अत्र शास्त्रीयः विचारः भिन्नः एव विभक्तिविषये, तं विचारं व्याख्यायां पठिष्यामः। अस्तु, अग्रिमं पदं गुणवृद्धि इति। गुणवृद्धि इत्यत्र प्रथमा विभक्तिः भवति, द्विवचनञ्च भवति। गुणश्च वृद्धिश्च गुणवृद्धि इति। इतरेतरयोगद्वन्द्वसमासः अत्र भवति। समीचीनम्। इति पदच्छेदः दृष्टः। इदानीं व्याख्या प्रवेष्टव्या। किं कथयति? इकः इति षष्ठ्यन्तशब्दः स्वरूपपरः इति। नाम इकः इति षष्ठ्यन्तं तत्र षष्ठ्यन्तः शब्दः वर्तते। षष्ठ्यन्तं पदम् इति नोक्तं। षष्ठ्यन्तः शब्दः स्वरूपपरः, नाम इक इति शब्दस्य षष्ठीविभक्तेः एकवचने किं रूपं भवति? इकः। तस्य षष्ठीविभक्त्यन्तस्य अत्र स्वरूपं गृहीतं वर्तते। कथयति? नपुंसकलिङ्गः। नपुंसकलिङ्गे च तस्य अत्र स्वीकारः कृतः वर्तते। अग्रे किं कथयति? प्रथमैकवचनान्तः। तत्र विभक्तिः का वर्तते? प्रथमा वर्तते। अपि च वचनं किं वर्तते? एकवचनं वर्तते। पङ्क्तिं श्रुत्वा कदाचित् भवतां ये इदं प्रथमतया एतादृशीं व्यवस्थां शृण्वन्तः सन्ति, तेषां पङ्क्तिं श्रुत्वा भ्रमः जायेत। यद्यपि किञ्चित् चर्चा एतादृशविषये संज्ञाप्रकरणेपि कृता अस्ति, तथापि अत्र विशेषेण क्रियते। अधुना साक्षात् उच्यमानम् अस्ति, अतः क्रियते। तत्र इकः इति रूपम् इक् इति हलन्तस्य कदापि प्रथमाविभक्तेः एकवचने भवितुं नार्हति, वयं जानीमः। इकः इति रूपं प्रथमाविभक्तेः बहुवचने भवति, अथवा प्रथमाविभक्तेः अथवा द्वितीयाविभक्तेः बहुवचने भवति, अथवा पञ्चमीविभक्तेः एकवचने भवति, अथवा षष्ठीविभक्तेः एकवचने भवति। प्रथमाविभक्तेः एकवचने इकः इति न तु सुतरान्न भवति। तर्हि तत्र उच्यते, व्याख्यायाः पङ्क्तेः अहं सरलतया अर्थं कथयन् अस्मि। पश्यन्तु, षष्ठीविभक्तेः एकवचने इकः इति रूपं भवति खलु। निष्पन्नं रूपं किम् अस्ति तत्र? इकः इत्येव अस्ति। वस्तुतः तत्र मूलशब्दः कः सम्पन्नः भवति? इकः इत्यत्र इक् इति शब्दः भवति, तस्मात् प्रत्ययः कः क्रियते? ङस्। ङस् ओस् आम् एकवचने ङस् इति प्रत्ययः क्रियते। तस्य किम् अवशिष्यते? अस् इति। अतः इक् अस् मेलनेन इकस् सु इत्यस्य सस्यरूपविसर्गे सति तत्र इकः इति भवति। तर्हि तत्र प्रत्ययसहितः भागः कः अस्ति? इकस् इति अस्ति। सकारस्य रुत्वानन्तरम् इकः इति लभ्यते। तत्र विद्यमानः प्रत्ययसहितः प्रत्ययसहितं यत् तत्र रूपं सम्पन्नं भवति इकः इति, अथवा विसर्गादपि पूर्वं तत्र इकस् इति शब्दः यः भवति ङस् इति प्रत्ययस्य योजनेन, तत् अत्र नाम इको गुणवृद्धि इत्यस्मिन् सूत्रे स्वरूपतया गृह्यते। नाम षष्ठ्यन्तस्य यद्रूपं भवति षष्ठीविभक्तेः एकवचने, तद्रूपं तस्य रूपस्य या आकृतिः वर्तते, तस्य रूपस्य आकृतिं स्वीकृत्य तस्याः आकृतेः अनुकरणं कृत्वा अत्र प्रथमान्ततया निर्देशः क्रियते। अवगम्यते वा न वा?
नाम षष्ठीविभक्तेः किं रूपं भवति इकः, तस्य तत्र प्रत्यययोजनेन इकस् इति जायते, तदनन्तरं सकारस्य स्थाने रुत्वं भवति, विसर्गः भवति। अतः तत्र इकस् शब्दः अत्र तस्य स्वरूपपरतया गृह्यते, तदेव कथयति किम्, इकः इति षष्ठ्यन्तशब्दः स्वरूपपरः। यद्यपि तत्र इकशब्दस्य षष्ठीविभक्तेः एकवचने इकः इत्येव, परन्तु अत्र तस्य षष्ठ्यन्तस्य निर्देशार्थं प्रकृते तस्य प्रथमान्ततया ग्रहणं क्रियते। अतः षष्ठीविभक्त्यां यत् निष्पन्नः प्रयोगः इकः इति, अथवा निष्पन्नं यत् पदं भवति इकः इति, तस्य इकः इति पदस्य तत्र निर्देशार्थम् अथवा विशिष्टस्य कस्यचित् प्रयोजनस्य कृते, तत्प्रयोजनं किं तत्तु सूत्रार्थं दृष्ट्वा स्पष्टीभविष्यति। विशिष्टस्य कस्यचित् प्रयोजनस्य सम्पूर्त्यर्थं षष्ठ्यां विभक्तौ यत् पदं वर्तते तस्य पदस्य स्वरूपं गृहीत्वा तस्य स्वरूपस्य एव अत्र ग्रहणं प्रथमान्ततया क्रियते। तत् किमर्थं, तस्य प्रयोजनं किं, तत्तु अनुपदमेव सद्यः एव स्पष्टीभविष्यति विषयः, सः विषयस्तु। अतः उक्तवान् किम् उक्तवान्, इकः इति षष्ठ्यन्तशब्दः स्वरूपपरः अपि च नपुंसकलिङ्गः, नाम नपुंसकलिङ्गत्वेन तद् अत्र स्वीक्रियते। यतः प्रथमान्तता यदि स्वीकर्तव्या तदा इकः, यथा मनस् इत्यस्य मनः इति रूपं भवति, तद्वत् इकस् इत्यस्य इकः इति भवति। मनः मनसि मनांसि, तर्हि अत्रापि इकः इकसि इकांसि। आं, द्विवचने अथवा बहुवचने अत्र प्रयोजनं नास्ति, अत्र तु एकवचने एव अस्य स्वीकारः भवति। यद्यपि षष्ठ्यन्तं यत् निष्पन्नं भवति पदम् इक् इति मूलशब्दस्य, तत्तु पुल्लिङ्गे अस्ति, एवं खलु, तत्तु पुल्लिङ्गे अस्ति, परन्तु तस्य स्वरूपं यद् अत्र गृहीतं, स्वरूपं नपुंसकलिङ्गे भवति, अतः तस्य स्वरूपस्य स्वरूपगतशब्दस्यापि अत्र नपुंसकलिङ्गता एव स्वीक्रियते। अतः किमुक्तं, नपुंसकलिङ्गः कथयति प्रथमैकवचनान्तः, प्रथमाविभक्तेः एकवचनं तत्र वर्तते इति। तर्हि प्रथमान्तं यत् इकः इति पदं स्वीकृतं, तत्पदं कस्य स्वरूपस्य अनुकरणं कृत्वा अत्र निर्देशार्थं स्वीकृतं वर्तते इति चेत् इक् इति शब्दस्य षष्ठ्यन्तं यत् पदं, तस्य षष्ठ्यन्तस्य पदस्य अनुकरणं विधाय अत्र तस्य स्वीकारः कृतः वर्तते। समीचीनं। तत्र इक् इत्यस्मात् ङसि सति इकस् इति भवति। इकस् इति तत्र इकस् इति ङस् प्रत्ययान्तं, नाम सुबन्तं वर्तते। ङस् इति सुप् अस्ति खलु, अतः तादृशस्य सुबन्तस्य अत्र अनुकरणार्थम् अत्र तस्य नपुंसकलिङ्गतया अत्र ग्रहणं कृत्वा अत्र इकः इति प्रथमान्ततया नपुंसकलिङ्गे निर्देशः कृतः वर्तते। समीचीनम्। अग्रे कथयति, सोर्लुकालुप्तत्वात् अत्वसन्तस्येति दीर्घो न। समीचीनं। नपुंसकलिङ्गे इदं वर्तते, अतः नपुंसकलिङ्गात् परतः यः सु इति वर्णः वर्तते तस्य लोपः भवति। अपि च हलन्त अपि अस्ति खलु, एषः हलन्तत्वं भजते, अतः हल्ङ्यादिना लोपः। हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन तस्य लुक् भवति, नाम तन्न तिष्ठति इति, एवं खलु। तर्हि येषां लुक् भवति, लुक् नाम एकप्रकारकः लोपविशेषः एव भवति इति वयं जानीमः, न वा? अतः तत्र किमुच्यते चेत्, पङ्क्तिं पश्यन्तु, सोः लुकालुप्तत्वात्, नाम सुप्रत्ययः यदा लुप्तः भवति तदा अत्वसन्तस्य दीर्घो न, नाम यदि परतः, नाम इकस् इत्यस्मात् शब्दात् यदि परतः सुप्रत्ययः तत्रैव स्यात्, तर्हि सुप्रत्यये परतः इकस् इत्यत्र अत्वसन्तस्य, नाम असन्तः शब्दः एषः वर्तते इकस् इति, यः स्वरूपपरतया गृहीतः वर्तते। अस्य उपधायाः दीर्घः स्यात्। उपधावर्णः कः अस्ति? इकस् इत्यत्र ककारोत्तरवर्ती अकारः, अतः इकास् इति स्यात्। पुनः सस्यरुत्वविसर्गे सति इकाः इति स्यात्। तर्हि सूत्रमपि किं स्यात्? इकाः गुणवृद्धिः इति। प्रथमाविभक्तेः एकवचने इकाः इति भवति, एवं खलु। अतः परन्तु अत्र सु इत्यस्य लोपः भवति,
लुकालुप्तत्वात् नाम तस्य लुक् शब्दमादाय लोपः भवति इति कृत्वा तत्र सुप्रत्ययस्य स्थितिः न तिष्ठति। नाम प्रत्ययलक्षणत्वम् आश्रित्य अङ्गकार्यं न भवति। अङ्गकार्यं किं वर्तते? उपधः दीर्घः। सोऽयं विषयः नाम एषा या पङ्क्तिः अस्ति सोर्लुकालुप्तत्वात् अत्वसन्तस्य इति दीर्घो न, अस्य विषयस्य अवगमने अधुना भवतां निश्चयेन क्लेशः भवितुम् अर्हति। कुतः? आदौ प्रत्ययलक्षणविधायकं सूत्रं न लुमत एतद् प्रत्ययलोपे प्रत्ययलक्षणम् इति पठनीयं, ततः परं न लुमताङ्गस्य इति पठनीयं, ततः परम् अत्वसन्तस्य च धातोः इति सूत्रं पठनीयम्। अतः भवन्तः अस्याः पङ्क्तेः पूर्णतया स्पष्टतां कदा करिष्यन्ति ज्ञायते वा? यदा शब्दाधिकारे न लुमताङ्गस्य इति सूत्रं पठिष्यन्ति। अतः भवन्तः अधुना वा एतत् पाठानन्तरं तत्र तस्मिन् पृष्ठे एकं लघुपुटकं संस्थाप्य अङ्कन्या विलिख्य स्थापयितुं शक्नुवन्ति, यस्मिन् पृष्ठे षड्लिङ्ग् प्रकरणे किमस्ति? प्रत्ययलोपे एतद् न लुमताङ्गस्य इति सूत्रम् अस्ति। तत्र विलिख्य एवं नोट्स् स्थापयन्तु यत् मया अस्य सूत्रस्य अत्र अवगमनं कृत्वा पुनः परिभाषाप्रकरणे व्याख्यायां सोर्लुकालुप्तत्वात् अत्वसन्तस्य इति दीर्घः न इति या पङ्क्तिः अस्ति सा पङ्क्तिः अवगन्तव्या अस्ति। भवन्तः अत्र अवगमिष्यन्ति। अपि च अपेक्षितं चेत् अत्वसन्तस्य च धातोः इति सूत्रमपि अन्वेषयन्तु। तत्रापि एकं लघुपुटम् अङ्कन्या विलिख्य स्थापयन्तु। मया अत्वसन्तस्य च धातोः इति सूत्रम् अवगत्य परिभाषाप्रकरणे पठिता पङ्क्तिः सोर्लुकालुप्तत्वात् अत्वसन्तस्य च धातोः इति दीर्घो न इति तस्यां पङ्क्तौ अस्य दीर्घत्वस्य विचारः मया तत्र स्फुटीकर्तव्यः अस्ति। परन्तु एतद् कदा किमर्थं वदन् अस्मि? यदि भवन्तः अत्र अस्याः पङ्क्तेः अर्थस्य स्पष्टीकरणं कर्तुम् अधुना काठिन्यम् अनुभवन्तः सन्ति तर्हि। यदि ईषदपि काठिन्यम् अनुभवन्तः सन्ति तर्हि यत् कार्यं मया उक्तं तद् अवश्यं कुर्वन्तु। तत् कार्यं कदाचित् सरलं कार्यं भो एतत् को वा करोति, स्वयमेव अग्रे स्पष्टता भविष्यति न, परन्तु एकवारं यदि करिष्यन्ति पठन्तः च यदा तत्र भवन्तः प्राप्स्यन्ति पुनः अत्र आगत्य एतां पङ्क्तिं पठिष्यन्ति तर्हि पौर्वापर्यसम्बन्धवशात् भवतां पूर्णतया स्पष्टता भविष्यति, भवताम् एव तत्र लाभः भविष्यति, भवतां शास्त्रे गतिः इतोपि विकसिता भविष्यति। भवतु अग्रे गच्छामः। सद्यः एषा पङ्क्तिः मया उक्ता, सामान्येन उक्ता, अवगमनं न जातं चेदपि त्यक्तुं शक्यते। अस्याः पङ्क्तेः तावदेव कार्यम् इकः इति पदं निर्मातव्यम्। अस्तु, अग्रे कथयति इकस् शब्दः इत्यर्थः। नाम अत्र मूलशब्दः यः वर्तते सः शब्दः इकस् इति वर्तते। तदेव षष्ठी विभक्तेः एकवचने इक् इत्यस्मात् ङस् प्रत्ययः, ङस् इत्यस्य अस् अवशिष्यते, इकस् इति भवति। तस्मात् सुप्रत्ययः भवति। सस्य ऋत्वविसर्गे सति पुनः स इत्यस्य ऋत्वमेव भवति। इकः इति प्रथमाविभक्तेः एकवचने सिद्धं भवति। परन्तु इदं प्रथमान्तं यत् पदम् अस्ति तत् प्रथमान्तं षष्ठ्यां विभक्तौ विद्यमानस्य इकः इति पदस्य स्वरूपस्य अनुकरणं विधाय अत्र निर्देशमात्रार्थं प्रयुक्तं वर्तते। एवं किल? तत्र प्रथमान्ततया निर्देशे अपि किं प्रयोजनम् अस्ति तत्तु भवन्तः सूत्रार्थं पठित्वा ज्ञास्यन्ति। तत्रापि विशेषेण यदा सूत्रार्थस्य कस्मिंश्चित् उदाहरणे प्रवृत्तिं करिष्यन्ति तत्र इतोपि विशेषेण अस्य च भवन्तः अर्थं तत्र स्फुटीकरिष्यन्ति। यत् किमर्थम् अत्र षष्ठ्यन्तम् अपि पदं तस्य स्वरूपं गृहीत्वा अत्र प्रथमान्ततया स्वीकृतं वर्तते इति। अग्रे कथयति उपतिष्ठते इति शेषः। नाम तत्र इकः उपतिष्ठते, तत्र उपतिष्ठते इति तत्र शेषः यः अस्ति सः तत्र योजनीयः भवति इति। तदपि नाम उपतिष्ठते नाम उपस्थितं भवति इति। नाम इकस् इति शब्दः उपस्थितः भवति। उपतिष्ठते नाम उपस्थितः भवति। क्व उपस्थितः भवति, किमर्थश्च उपस्थितः भवति, तत्तु सर्वं वयम् अग्रे अचिरेण एव ज्ञास्यामः। नाम सूत्रस्य अस्य एव तत्र व्याख्यानसमये अग्रे स्फुटी भविष्यति। नाम सूत्रार्थपठनसमये ज्ञातं भविष्यति।
समीचीनम्। अग्रे किं कथयति तत् पश्यामः। वृद्धिरादैच् अदेङ् गुणः इत्यतः वृद्धिः इति गुण इति चानुवर्तते। समीचीनम्। अष्टाध्याय्यां तृतीयं सूत्रं भवति। वृद्धिरादैच् इति प्रथमं सूत्रं वर्तते, तत्र वृद्धिशब्दः अस्ति एव। अपि च गुणः अदेङ् गुणः इत्यत्र गुण इति शब्दः वर्तते, अतः तस्यापि अत्र अनुवृत्तिः भवत्येव। अतः अपि च सूत्रे अपि गुणवृद्धिः शब्दौ स्तः इत्यपि बुद्धौ स्थापनीयं। गुणशब्दः अपि सूत्रे वर्तते, वृद्धिशब्दोऽपि सूत्रे वर्तते, परन्तु सतोः तयोः शब्दयोः पुनरपि इको गुणवृद्धिः इत्यस्मात् वृद्धिशब्दस्य ग्रहणम्, अदेङ् गुणः इत्यस्मात् सूत्राच्च गुणशब्दस्य ग्रहणं यत् कृतं, तस्य ग्रहणे किं प्रयोजनम् इति चेत् तदपि प्रयोजनं भवताम् अचिरात् स्पष्टं भविष्यति। भवतु। ततः अग्रे किं कथयति। इति शब्दः अध्याहार्यः। इति यः शब्दः वर्तते तस्य अध्याहारः कर्तव्यः। समीचीनम्। तत्र सूत्रार्थे पश्यन्तु। इति शब्दः मध्ये उक्तः वर्तते। गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयेते तत्र इकः इति। अस्तु, अग्रे कथयति यत्र विधीयते तत्र अपि अध्याहार्यम्। यत्र विधीयते तत्र इत्यपि अध्याहार्यम्। अस्य अध्याहारः कर्तव्यः। यत्र विधीयते तत्र इति एतावतः समुदायस्य सूत्रे पश्यन्तु, सूत्रार्थे पश्यन्तु। गुणवृद्धि यत्र गुणवृद्धि विधीयेते तत्र, अर्थात् यत्र विधीयेते तत्र इति एतत् पदत्रयं, यत्र इति विधीयेते इति तत्र इति च इति एतत् पदत्रयमपि अत्र अध्याहार्यम्। अध्याहारश्च कः इति संज्ञाप्रकरणे विस्तरेण उक्तं वर्तते। अतः एतेषामपि त्रयाणामत्र अध्याहारः कर्तव्यः सूत्रार्थस्य सम्पूर्णतायै। अग्रे कथयति गुणवृद्धिः इत्युपचार्य क्षन्तव्यः गुणवृद्धिः इत्युच्चार्य गुणवृद्धिः गुणः वृद्धिः इति अनयोः द्वयोः पदयोः उच्चारणं कृत्वा यत्र गुणवृद्धिः विधीयेते, यत्र गुणस्य अपि च वृद्धेः विधानं क्रियते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति योजना। नाम तत्र इकः इति षष्ठ्यन्तस्य पदस्य उपस्थितिः भवति इति योजना। नाम इति सूत्रस्य अस्माभिः अर्थः एतया योजनया ज्ञातव्यः इत्यर्थः। समीचीनं। तदाह किमाह गुणवृद्धिशब्दाभ्याम् इत्यादिना उपतिष्ठते इति, अर्थात् तत्र मूले सूत्रार्थः द्रष्टव्यः। मूले किम् उच्यते अवधानेन पश्यन्तु। एतावत्पर्यन्तं तु इको गुणवृद्धिः इति एतस्य सूत्रार्थः कथं सिद्धः भवति, कथं सूत्रार्थः लभ्यते, तत्र कस्य अनुवर्तनं स्वीकर्तव्यं, कस्य अध्याहारः कर्तव्यः, कः च शेषः भवति इति सर्वमपि उक्त्वा, नाम सूत्रार्थस्य निर्माणाय यद्यत् सर्वमपेक्षितं तत्तत् सर्वमपि अस्माकं कृते बोधयित्वा इदानीं सूत्रार्थं पश्यन्तु इति कथयति। कः व्याख्याता किं कथयति? सूत्रार्थे मूले किम् उच्यते? गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयेते इति, तत्र इकः इति पदं षष्ठ्यन्तम् उपतिष्ठते इति। नाम तत्र सूत्रस्य इतोपि सरलतया अर्थं कथयामि यदि, तर्हि सूत्राणि भवन्ति खलु, यैः गुणविधानं क्रियते अपि च यैः वृद्धिविधानं क्रियते, तत्र तेषु सूत्रेषु यदि गुणशब्दः उच्चारितः वर्तते, गुण इति एवम् आनुपूर्विरूपः गुणशब्दः यदि उच्चारितः भवति, अथवा वृद्धिविधायकसूत्रे वृद्धिसूत्रः व ऋ द ध इ वृद्धि इति शब्दः यदि उच्चारितः भवति,
नाम एतयोः द्वयोः अथवा अनयोः द्वयोः कस्यचित् एकस्य तत्र उच्चारणं कृत्वा, नाम साक्षात् गुणविधायके सूत्रे अनयोः पठनं कृत्वा, साक्षात् गुणविधायके सूत्रे गुण इति शब्दस्य पठनं कृत्वा, अथवा वृद्धिविधायके सूत्रे साक्षात् वृद्धिशब्दस्य पठनं कृत्वा यत्र गुणस्य विधानं क्रियते अथवा वृद्धेः विधानं क्रियते तत्र इकः इति पदम् उपतिष्ठते। उपतिष्ठते कथयति व्याख्याता संगतं भवति इत्यर्थः। तत्र स्वतः एव स्वयमेव इकः इति पदम् आगत्य उपस्थितं भवति इत्यर्थः। ज्ञायते किल? अतः तत्र इतोपि स्पष्टता तु उदाहरणे भविष्यति। अतः वयं तादृशानि सूत्राणि यत्र यत्रापि अग्रे द्रक्ष्यामः। यत् सूत्रं गुणविधायकम् अस्ति, अपि च तत्र गुणविधायकसूत्रे गुण इति शब्दः अपि अन्तर्भवति इति। यथा आदगुणः इत्येव अस्ति। आदगुणः इति तु भिन्नः, मिदेर्गुणः इति शब्दः वर्तते। आदगुणः इत्यत्रापि गुणशब्दः उच्चारितः वर्तते। मिदेर्गुणः इति उदाहरणतया स्वीकरिष्यामः वयम् अग्रे। अथवा यथा वृद्धिशब्दः भवति, एवं खलु, मृजेर्वृद्धिः इति कथयामः। तर्हि तत्र तत्तद् वृद्धिविधायकेषु सूत्रेषु साक्षात् एतस्य नाम गुणशब्दस्य अपि च वृद्धि इति शब्दस्य उच्चारणं साक्षादेव कृतं वर्तते। तर्हि सूत्रेण उच्यते गुणः भवतु, सूत्रेण उच्यते वृद्धिः भवतु। तर्हि गुणः कस्य भवतु, वृद्धिः कस्य भवतु इति एतादृश आकाङ्क्षायां तत्र स्वयमेव इकः इति पदम् आगत्य उपस्थितं भवति, षष्ठ्यन्तं पदम्। नाम इकः स्थाने गुणः भवतु इति एतया परिभाषया तत्र आगत्य उच्यते। अथवा इकः स्थाने एव तत्र वृद्धिः भवतु इत्यपि एतया परिभाषया आगत्य सूच्यते। एवमस्ति विषयः। समीचीनम्। इति तु सामान्यतया अस्माभिः सूत्रार्थः दृष्टः। उदाहरणेषु यदा वयं सङ्गतिं करिष्यामः तर्हि विषयः इतोपि पूर्णतया स्पष्टतां यास्यति। एवं तर्हि अग्रे किं कथयति इति चेत्, उपाद्देवपूजा सङ्गतिकरण इत्यात्मने पदम्। उपतिष्ठते इति पदस्य विषये कथयन् अस्ति। नाम उपतिष्ठते इति पदे आत्मने पदं कथं? स्था धातुः तु तत्र परस्मैपदी धातुः वर्तते खलु, न वा? अतः तिष्ठति इति प्रयोगः, उपतिष्ठति इति कुतः न इति चेत् भोः कस्याञ्चित् अवस्थायाम् एषः धातुः तत्र आत्मनेपदी अपि भवति। सर्वथा परस्मैपदी एव स्था धातुः इति न भवति। तत्र उप इति उपसर्गः यदि अस्ति तर्हि तत्र एकं वार्तिकम् अस्ति, तेन वार्तिकेन तत्र आत्मनेपदविधानं क्रियते। तद् किं वार्तिकम् इति चेत् उपाद्देवपूजासङ्गतिकरण इत्यादौ न, तत्र समग्रं वार्तिकं न दत्तवान् एषः। समग्रं वार्तिकम् एवं भवति, अहं वदामि। देवपूजासङ्गतिकरण देवपूजासङ्गतिकरणमित्रपथिष्व इति वाच्यम् इति वार्तिकम् अस्माभिः आत्मनेपदप्रकरणे पठिष्यते। तत्र अस्य वार्तिकस्य स्पष्टता करिष्यते। परन्तु तेन वार्तिकेन अत्र उपतिष्ठते, उप इति उपसर्गपूर्वकस्य स्था धातोः आत्मनेपदं भवति इत्युक्तम्। अतः प्रयोगः तत्र भवति उपतिष्ठते इति। नाम तत्र प्रयोगे आत्मनेपदव्यवस्थाम् उक्तवान् एषः ग्रन्थकारः, तावदेव, नास्ति अन्यः विशेषः। अग्रे कथयति, सोऽयं पदोपस्थितिपक्षः भाष्यादौ सिद्धान्तितः इति। नाम यत्र गुणः भवति, यत्र वृद्धिः भवति, नाम यत्र गुणः इति शब्दमुच्चार्य गुणविधानं केनचन सूत्रेण क्रियते, अथवा वृद्धिः इति शब्दमुच्चार्य यत्र वृद्धिविधानं केनचन सूत्रेण क्रियते, तर्हि तत्र इकः इत्यस्य पदस्य उपस्थितिः भवति। नाम आगत्य इकः इति षष्ठ्यन्तम उपतिष्ठते। तदा अर्थः आगच्छति गुणः इक् वर्णस्य स्थाने भवतु, अन्येषां स्थाने न भवतु। अथवा वृद्धिः
इकवर्णस्य स्थाने एव भवतु, अन्येषां स्थाने न भवतु इति। क्व यत्र तत्र नाम इको गुणवृद्धि इत्यस्याः परिभाषायाः यत्र प्रसङ्गः भवति, यत्र च गुणः वृद्धिः च विधीयमानः भवति इति। अतः तादृशः एषः पक्षः भाष्यादौ नाम पदस्य उपस्थितिः एवं तत्र आगत्य भवति, अपि च तेन पदेन नाम इकः इति षष्ठ्यन्तेन पदेन तत्र उपस्थितेन अयमर्थः ज्ञाप्यते, नाम इकः स्थाने गुणः भवतु अथवा इकः स्थाने वृद्धिः भवतु इति भाष्यादौ तत्र सिद्धान्तः उक्तः भवति इति। अग्रे किं कथयति? सार्वधातुकार्धधातुकयोः मिदेर्गुणः इत्याद्युदाहरणं, नाम इमानि उदाहरणानि सन्ति। एवं खलु? तत्र आदौ मिदेर्गुणः इति पश्यामः, तदनन्तरं सार्वधातुकार्धधातुकयोः इत्यस्यापि उदाहरणं द्रक्ष्यामः। तत्र मिदेर्गुणः इति सूत्रं किं कथयति इति चेत्, मिद् धातुः यः भवति तस्य धातोः गुणः भवति इत्युच्यते, एवं किल? तत्र निमित्तं भवति शित् प्रत्ययः, नाम मिदेः अङ्गस्य इकः गुणः भवति शिति प्रत्यये परतः। सूत्रार्थः ध्यानेन अवगन्तव्यः, ध्यानेन बुद्धौ स्थापनीयः। अस्माभिः रूपं निर्मातव्यं वर्तते मेद्यति। किं रूपं निर्मातव्यं? मेद्यति। तत्र धातुः कः? मिद्। यद्यपि निमिदा स्नेहने इति मूलधातुः भवति, परन्तु अत्र मेद्यति इत्यत्र धातुः कः इति पृच्छामः चेत् तदेव निमिदा इत्यस्य मिद् इति अवशिष्यते। अतः मिद् इति धातोः तत्र गुणः भवति, नाम सूत्रं दृष्ट्वा तु एतावदेव ज्ञायते। मिद् इति धातोः गुणः भवति कदा? शिति परतः। तत्र शिति एतस्य तु तत्र अनुवृत्तिः अनुवृत्त्या तत्र शिति इति अर्थः लभ्यते, एवं किल? परन्तु सूत्रेण किम् उच्यते? सूत्रेण नाम सूत्रं दृष्ट्वा तु एतावानेव अर्थः अन्तर्भवति खलु, एतावानेव अर्थः ज्ञायते। कः अर्थः? नाम मिद् इति धातुः यः वर्तते तस्य गुणः भवतु इत्युच्यते। परन्तु मिद् इति धातौ अपि कस्य गुणः भवतु इत्यस्ति खलु तत्र विचारः। मिद् इति धातौ अपि गुणः कस्य स्थाने भवतु इति तु न उक्तं खलु। मिदेर्गुणः इत्यनेन सूत्रेण गुणः उच्यमानः वर्तते, परन्तु सः गुणः कस्य स्थाने भवतु इति न खलु उच्यमानं वर्तते। अतः अत्र परिभाषा आगत्य कथयति का? इको गुणवृद्धि, नाम तदेव मिदेर्गुणः इत्यनेन सूत्रेण एतावदेव उक्तं। मिद् धातु तत्र इका निर्देशः कृतः वर्तते, मिदेः इति षष्ठ्यन्तं वर्तते। नाम तत्र मिद् इति यः धातुः वर्तते तस्य धातोः गुणः भवतु इत्येव उक्तम्। तस्य धातोः नाम मिद् इत्यत्र मकारस्य स्थाने गुणः भवतु वा, अथवा मकारोत्तरवर्ती इ अस्ति तस्य गुणः भवतु वा, अथवा द अस्ति तस्य गुणः भवतु वा इति न वा? यतः तत्र मिदेः इति षष्ठ्यन्तम् अस्ति पदं। षष्ठ्यन्तं यदि पदम् अस्ति तर्हि तत्र काचित् अन्यापि परिभाषा उपतिष्ठते। का? अलोन्त्यस्य। षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः आदेशो भवति इत्युच्यते। तर्हि मिद् इत्यस्य अन्ते कः अस्ति? द इति वर्णः वर्तते। तर्हि तस्य द वर्णस्य स्थाने कश्चन अपि गुणवर्णः भवतु वा न वा? तर्हि द इत्यस्य स्थाने गुणवर्णाः कति सन्ति? त्रयः वर्तन्ते, एवं किल? तत्र ए अ ए ओ एषु त्रिषु वर्णेषु कश्चन गुणवर्णः अस्य दकारस्य स्थाने भवतु। परन्तु तथा चेत् मेद्यति इति प्रयोगः सेत्स्यति वा? न खलु। मेद्यति इति प्रयोगः तु तदैव सेत्स्यति यदा मिद् धातोः तत्र
तिप् प्रत्यये परतः शन् प्रत्यये च परतः मिद् य ति इत्यवस्थायां मिद् इत्यत्र विद्यमानः यः इ इति वर्णः वर्तते तस्य इ इति वर्णस्य स्थाने ए यदा भवति ए इति तदेव मेद्यति इत्यनेन मिदेर्गुणः इत्यनेन गुणे सत्येव तस्य इकारस्य स्थाने ए इति भवति अतः मेद् यति मेद्यति इति प्रयोगं वयं साधयामः परन्तु अस्य प्रयोगस्य साधने नाम यदा वयं गुणं कुर्वन्तः भवामः तर्हि गुणः कस्य स्थाने कर्तव्यः इति जिज्ञासायां तर्हि पश्यन्तु मिदेर्गुणः इति गुणविधायके सूत्रे गुणशब्दः साक्षात् उच्चारितः वर्तते एतदेव अपेक्षितं कस्य कृते इको गुणवृद्धिः इति एतस्य सूत्रस्य कृते इको गुणवृद्धिः इत्यनेन किमुच्यते ध्यानेन सूत्रार्थं पश्यन्तु गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयेते अत्र गुणस्य प्रसङ्गः अस्ति अतः गुणशब्देन नाम गुणशब्दम् उच्चार्य यत्र गुणस्य विधानं क्रियते गुणशब्दः कुत्र उच्चारितः वर्तते सूत्रकारेण मिदेर्गुणः इत्यत्र गुण इति शब्दः उच्चारितः वर्तते सूत्रे अपि वर्तते अतः किमुच्यते गुणशब्दम् उच्चार्य अथ अस्य अभिप्रायः एषः कः गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयते नाम गुण इति शब्दम् उच्चार्य यत्र गुण इति शब्दः नाम गुण इत्यस्य विधानं यत्र क्रियते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते अर्थात् इकः स्थाने इति एषः अर्थः स्वयमेव आगत्य तत्र युक्तः भवति आटोमेटिकलि यद् वदामः सर्वत्रापि शास्त्रे यत्र गुण इति शब्दम् उच्चार्य गुणः उच्यते अथवा वृद्धिशब्दम् उच्चार्य वृद्धेः विधानं क्रियते तत्र इकः इति स्वयमेव आगत्य इति पदं स्वयमेव आगत्य षष्ठ्यन्तम् उपस्थितं भवति तर्हि तत्र किमुच्यते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते तर्हि मिदेर्गुणः इत्यत्रापि मिद् धातोः कस्यां स्थितौ वयं स्मः मिद् याति इत्यत्र मिद् धातोः गुणः भवतु इत्युच्यते तर्हि मिद् धातोः कस्य गुणः भवतु इति चेत् तत्र इको गुणवृद्धिः इति परिभाषा आगत्य कथयति मिद् धातौ यः इक् अस्ति तस्य इकः स्थाने गुणः भवतु इत्युच्यते वा न वा एवं तर्हि तत्र मिद् इति धातौ इक् कः वर्तते इति चेत् मकारात् परः यः इकारः सः अस्ति अत्र इक् मिद् इत्यत्र अतः तस्य इकारस्य स्थाने गुणः भवति स च गुणवर्णः अत्र स्थानसाम्यात् एकारः एव आगच्छति अतः ए इति भवति अतः म ए द्यति मेद्यति इति प्रयोगः अस्माकं पुरतः उपलब्धः भवति एवं किल अतः अत्र अस्माभिः दृष्टं नाम सूत्रार्थस्य कथं सङ्गतिः भवति इति अपि च तत्र इकः इति प्रथमान्तं किमर्थं स्वीकृतम् इत्यपि भवद्भिः किञ्चित् ज्ञातं स्यात् तत् सूत्रार्थं ध्यानेन पश्यन्ति यदि अवगम्यते नाम गुणवृद्धिशब्दाभ्यां यत्र इकः इति पदम् उपतिष्ठते इति खलु उच्यते इकः इति षष्ठ्यन्तं यत्र उपतिष्ठते इति एवं खलु तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते नाम इकः इति तत्र षष्ठ्यन्तस्य स्वरूपं गृहीत्वा प्रथमान्ततया सूत्रे यदि निर्देशः न कृतः अभविष्यत् तर्हि अयमर्थः अस्माकं पुरतः न लभ्यते स्म कः इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति न वा यदि साक्षात् इकशब्दस्य एव षष्ठीविभक्तिः अत्र प्रयुक्ता अभविष्यत् तर्हि तु तत्र यः इक् वर्तते तस्य इकः स्थाने गुणः भवति वृद्धिश्च भवति इत्येव अर्थः तत्र भवति स्म परन्तु तस्मिन् वर्णसमुदाये यः इक् वर्तते तस्य इकः स्थाने गुणः भवति अथवा वृद्धिः भवति इति अर्थः न लभ्यते स्म अतः स्पष्टप्रतिपत्त्यर्थम् अत्र इकः इति षष्ठ्यन्तस्य प्रथमान्ततया ग्रहणं क्रियते इति अस्ति कश्चन विषयः यः पूर्वमुक्तः तत्र पौर्वापरे सम्बन्धपूर्वकम् अधुना मया भवतां पुरतः अत्र विचारितः एवञ्च एवमेव तत्र नाम इको गुणवृद्धिः इति परिभाषाकारणेन तर्हि अस्माकं सविधे अर्थः उपलब्धः भवति कः
मिदेः अङ्गस्य गुणः अङ्गस्य इकः गुणः भवति। अङ्गस्य इति तत्र अङ्गस्य अधिकारे मिदेर्गुणः इति पठितं भवति सूत्रम् अतः मिदेः अङ्गस्य इकः गुणः भवति शिति प्रत्यये परतः इति खलु। तर्हि मिदेः अङ्गस्य इकः नाम अङ्गस्य इकः, तत्र इकः इति अर्थः कुतः लभ्यते इति चेत् एतस्याः परिभाषायाः सहकारेण लभ्यते इति एकम् उदाहरणम् अस्माभिः मिदेर्गुणः इत्यस्य प्रथमतया दृष्टं। तत्र सार्वधातुकारधातुकयोः इत्यस्यपि एकम् उदाहरणं दृष्ट्वा वयम् अस्य सूत्रस्य अवशिष्टे विचारे अग्रे प्रवेक्ष्यामः। अद्य तावत् प्रथमे पाठे एतावानेव विषयः अत्र भवतु। अत्रैव वयं मङ्गलं करिष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च परिभाषाप्रकरणस्य एषः प्रथमः पाठः समाप्तिं गच्छति। अग्रिमे पाठे वयम् उपस्थिताः भवामः। एतस्य सूत्रस्य अवशिष्टं विचारमादाय अग्रिमे च विचारे प्रवेशं करिष्यामः। नमः सर्वेभ्यः श्रोत्रियेभ्यः।